अभिवादे अहमस्मि गवीषद् द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। विनेश फोगाट इत्येषां मल्लक्रीडातः संन्यासमुद्घुष्टवती। एक्स इति जनसञ्चारपटले अलिखत्, मातः मल्लक्रीडा मत्तः विजयमवाप्नोत्, अहं पराजिता जाता, भवत्याः स्वप्नः मम साहसं सर्वमपि ध्वस्तं जातमिति। पेरिस ओलंपिक प्रतियोगितायाम् इतिहासरचनक्रमे पदमेकं दूरं नीरज चोपड़ः। सततं द्वितीयवारं स्वर्णपदकाय भवेत् दृष्टिः। तत्रैव कांस्यपदकाय भारतीय हॉकी दलं स्पेन दलेन समं भवेत्। न्यूजीलैंड राजधान्यां वेलिंगटन इत्यत्र राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अन्ताराष्ट्रीय शिक्षा सम्मेलने समबोधयत्। उक्तवती यत् भारतेन शिक्षा क्षेत्रे कृतास्ति उल्लेखनीया प्रगतिः। सामाजिक परिवर्तनार्थं राष्ट्र निर्माणार्थं च माध्यमरूपा भवति शिक्षा इत्यपि असौ प्रत्यपादयत्। लोकसभायाम् अद्य उपस्थितं भवेत् वक्फ सम्बद्धं विधेयकद्वयम्। 55-90-तमे वर्षे निर्मित वक्फ विधौ 40 अधिकानां संशोधनानां प्रस्तावः। विपक्षेण संसदः स्थायी समिति समक्षं विधेयकम् उपस्थापयितुं पृष्टम्। जम्मूकाश्मीरे निर्वाचनसज्जताः समीक्षितुम् अद्य श्रीनगरं प्राप्नुयात् निर्वाचनायोगीयं दलम्। राजनीतिकदलैः सह भवेदुपवेशनम्। शीर्षन्यायालयद्वारा निर्वाचनाय अन्तिमावधिः सेप्टेम्बर् मासिकः 30 दिनाङ्कः सूचितः इति। मध्यावधिककार्यवाहकपदस्य शपथं स्वीकुर्यात् मोहम्मद यूनुस इत्यसौ। बांग्लादेशे स्थितिः अधुनापि नास्ति समीचीना। अधुना वार्ताः विस्तरेण। विनेश फोगाट इत्येषां मल्लक्रीडातः संन्यासम् उद्घुष्टवती। एक्स इति जनसञ्चारपटले असौ अलिखत्, मातः मल्लक्रीडा मत्तः विजयम् अवाप्नोत्, भवत्याः स्वप्नः मम साहसं सर्वमपि ध्वस्तं जातम्। इतोपि शक्तिः मयि नास्ति। 1920-तमवर्षात् 24-द्विसहस्रतमवर्षपर्यन्तं यावत्याः मल्लक्रीडायाः समाप्तिः। अहं सर्वेषाम् आधमर्ण्यं बिभर्मि, क्षम्या अहम्। केंद्रीय खेल मंत्री डॉक्टर मनसुख मांडवियाः लोकसभायां विनेश फोगाट प्रकरणे वक्तव्यं प्रकाशितवान्। असौ सदनं संसूचितवान् आसीत् यत् विनेश फोगाट इत्येतस्याः भारः क्रीडाभारवर्गस्य अपेक्षया 100 ग्राममितः अधिकः अंकितः, येन क्रीडायै तस्याः अयोग्यत्वं घोषितम्। खेलमन्त्री उक्तवान् भारतीय ओलंपिक संघेन एतस्मिन् प्रकरणे अन्ताराष्ट्रीय मल्लसंघस्य समक्षं विरोधः उपस्थापितः। तत्रैव एतस्मिन् प्रकरणे प्रधानमन्त्री IOC इति भारतीय ओलंपिक संघस्य अध्यक्षया PT उषा इत्यनया सह संभाष्य उचितकार्याचरणाय निर्दिष्टवान्। विनेश का वजन 50 किलो 100 ग्राम पाया गया, इसलिए वे स्पर्धा के लिए अयोग्य घोषित की गई। इस मामले को लेकर भारतीय ओलंपिक संघ ने अंतर्राष्ट्रीय कुश्ती संघ से कड़ा विरोध भी दर्ज किया है। नेशनल भारतीय ओलंपिक संघ की अध्यक्षा PT उषा भी अभी पेरिस में है। प्रधानमंत्री जी ने स्वयं उसके साथ बातचीत करके उचित कार्यवाही करने के लिए, उचित एक्शन लेने के लिए भी उसको कहा गया है। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः फिजी देशस्य द्विदिनात्मकात् आधिकारिकप्रवासात् परं न्यूजीलैंड देशं सम्प्राप्तवती। सा न्यूजीलैंड देशस्य गवर्नर जनरल पदासीनायाः डेम् सिंडी किरो इत्येतस्याः आमन्त्रणानुगुणं न्यूजीलैंड देशे अस्ति। तस्याः औपचारिकं पारम्परिकं च भव्यं स्वागतं तत्र जातम्। एतस्मिन् अवधौ राष्ट्रपतिपदासीना द्रौपदी मुर्मुः गवर्नर जनरल किरो इत्येतया सह द्विपक्षस्तरीयसमुपवेशनात् परं तत्रत्यं प्रधानमन्त्रिणं क्रिस्टोफर लक्सन इत्येतम् अपि सम्मिलेत्।
तावत् राष्ट्रपतिपदासीना हि द्रौपदी मुर्मुवर्या तत्रत्ये वेलिंग्टन नगरे अन्ताराष्ट्रीय शिक्षा सम्मेलनमपि सम्बोधितवती। Education is not just an individual endeavor, but also a vehicle for social change and nation building. Education should be creative and touch all aspects of people's life, be it economic, intellectual, artistic, economic, social, or spiritual. Education enables society to create leaders, thinkers, guides, protectors, and keepers of the conscience of society. Education is the cornerstone of a nation's progress and advancement. लोकसभायाम् अद्य वक्फ सम्बद्धं विधेयकद्वयम् उपस्थापितं भवेत्। केन्द्रीय मंत्री किरेन रिजिजुः विधेयकद्वयम् एतत् उपस्थापयेत्। ध्यातव्यमस्ति यत् 1995-तमे वर्षे निर्मित वक्फ विधौ 40 संशोधनानां प्रस्तावः अस्ति। विपक्षेण तावत् संसदः स्थायी समिति समक्षं विधेयकम् उपस्थापयितुं पृष्टमस्ति। जम्मू काश्मीर विधानसभा निर्वाचनं शीघ्रमेव भवेत्। एतदवलम्ब्य निर्वाचन आयोगस्य दलम् अद्य प्रदेशस्य द्विदिवसीये प्रवासे गच्छेत्। दलमद्य कश्मीरं प्राप्य निर्वाचन सज्जताः समीक्षेत। आयोगस्य अधिकारिणः तत्र राजनीतिकदलानां नेतॄन् सम्मिल्य निर्वाचन प्रक्रियायां चर्चां कुर्युः। अवधातव्यं यत् शीर्षन्यायालयेन तत्र निर्वाचन आयोजनाय अन्तिमावधिः सेप्टेम्बर् मासस्य 30 दिनाङ्कः सूचितः अस्ति। निर्वाचनायोगेन नवराज्यानां 12 राज्यसभासनेषु निर्वाचनाय दिनाङ्कः उद्घोषितः। असम बिहार महाराष्ट्रेषु प्रतिराज्यम् आसनद्वये निर्वाचनं भविष्यति। ओडिशा हरियाणा राजस्थान मध्यप्रदेश तेलंगाना त्रिपुरा राज्येषु प्रतिराज्यम् एकस्मिन् आसने निर्वाचनं संकल्पितमस्ति। निर्वाचनाय अधिसूचना ऑगस्ट मासिके 14 दिनाङ्के प्रकाशिता स्यात्। नामाङ्कनाय च अन्तिमावधिः अस्य मासस्य एव 21 दिनाङ्कः भवेत्। लोकसभा निर्वाचनकारणेन रिक्तासनेभ्यः एताभ्यः सेप्टेम्बर् मासस्य 3 दिनाङ्के निर्वाचनम् आयोजयिष्यते। परिणामः च समानदिने एव प्रकाशयिष्यते इति। राहुल गांधी द्वारा सदने पृष्टं संविधान सम्बद्धं प्रश्नमालक्ष्य केन्द्रीय मंत्री जेपी नड्डा तम् आक्षिप्तवान्। राहुल गांधी इत्येषः मिथ्यासूचनां प्रसारयति इति केन्द्रीय मंत्री आरोपितवान्। केन्द्रीय मंत्री संविधान विषयमवलम्ब्य समग्रं कांग्रेस दलं तर्जितवान्। असौ तत्र उक्तवान् यत् कांग्रेस दलीये शासनकाले नैकवारं संविधानस्य अपमाननम् अनेन दलेन कृतं। भाजपा दलं तु संविधान सुरक्षायै सर्वदा सर्वथा च प्रतिबद्धमस्ति। 25 जून 1975 रातों रात और एक बार नहीं 90 टाइम्स, मोर देन 90 टाइम्स चुनी हुई सरकारों को गिराने का काम किया है और संविधान की धज्जियां उड़ाई हैं तो इन्होंने उड़ाई। आपकी सरकार ने 2 बार प्रतिबंध लगाने की कोशिश की। आपकी सरकार ने 1,25,000 लोगों को मीसा और डीआईआर में जेल के पीछे 2 साल डाला, लेकिन राष्ट्रीय स्वयंसेवक संघ उतना ही मजबूत होकर के निकल करके आया क्योंकि वो राष्ट्र प्रेमी, देश प्रेमी, इस मिट्टी के साथ जुड़ा हुआ संगठन है। और भारतीय जनता पार्टी पूरी ताकत के साथ मां भारती की सेवा में मोदी जी के नेतृत्व में लगी है। प्रियम्बल की रक्षा की गई है और प्रियम्बल की रक्षा की जाएगी। आपदलीयः सांसदः संजय सिंहः अतः सपा दलीयः राष्ट्रीय प्रवक्ता च अनूप संडा इत्येषः न्यायालयपक्षतः इतोपि एकं घातं प्राप्तवन्तौ। सांसद विधायक न्यायालयेन दण्डविरुद्धम् अनयोः याचिका निरस्तीकृता। 20 मासेभ्यः पूर्वं घोषितं सार्धैकमासात्मकं दण्डनं न्यायालयेन पुनः प्रवर्तितम्। विशेषलोकाभियोजकः वैभव पाण्डेयः संसूचितवान् यत् आम आदमी पार्टी इति दलस्य राज्यसभायां वर्तमानसांसदः संजय सिंहः, पूर्वसदस्याः च कमल श्रीवास्तव, विजयकुमार, संतोष, सुभाष चौधरी इत्येते पुरा जनसमस्याः आलक्ष्य मार्गावरोधं कृतवन्तः आसन्। एतेषां सर्वेषां विरुद्धं तदा अभियोगः पञ्जीकृतः आसीत्। तत्कालीनेन विशेष
दण्डाधिकारिणा योगेश यादवेन 23-द्विसहस्रतमवर्षस्य जनवरी मासस्य 11 दिनाङ्के सर्वेभ्यः 6 आरोपिभ्यः दोषित्वेन उद्घुष्य दण्डः श्रावितः आसीत्, यस्य अन्तर्गतं सर्वेभ्यः सार्धैकमासपरः कारावासः अथ प्रत्येकस्मिन् सार्धैकसहस्ररूप्यात्मकः अर्थदण्डः अपि सूचितः आसीत्। हिमाचलप्रदेशे मेघस्फोटेन दुरापन्नायाः स्थितेः पश्चात् रामपुरस्य समेज इत्याख्ये ग्रामे साहाय्यसमुद्धारान्वेषणाभियानं साम्प्रतं जायमानमस्ति। सुन्नी जलबन्धस्य समीपे डोगरी ग्रामे समुद्धारकर्मणि रतैः दलैः एकस्य युवकस्य शवः प्राप्तः। समुद्धारदलैः एतावता 6 शवाः प्राप्ताः, एतेषु 3 स्वपरिवारस्य सदस्यैः परिचायिताश्च। बांग्लादेशः सम्प्रति राजनीतिपरायाः अस्थिरतायाः, हिंसायाः, संघर्षस्य च गह्वरे पतितः सन् सङ्कटापन्नः अस्ति। प्रचण्डविरोधप्रदर्शनात् परं शासनपरिवर्तनस्थितिवशात् प्रधानमन्त्रिपदासीना शेख हसीना इत्यसौ अपि त्यागपत्रं प्रदाय देशं त्यक्तवती। तत्रत्येन राष्ट्रपतिना संसदः विघटनं विधाय नोबेल् पुरस्कारविजेतुः मोहम्मद यूनुस् इत्यस्य नेतृत्वे एतन्मध्ये प्रशासनं सङ्घटितमस्ति। बांग्लादेशे मध्यावधिककार्यवाहकपदस्य शपथं स्वीकर्तुं मोहम्मद यूनुस् इत्यसौ अद्य सिद्धः स्यात्। ततः सूचना एषा अवाप्यते यत् अचिरात् एव सर्वैः राजनीतिपरैः दलैः सह चर्चां विधाय एतन्मध्यकालिकस्य प्रशासनस्य सर्वेषां सदस्यानां विषये अन्तिमनिर्णयः जायेत इति। पेरिस ओलिम्पिक इत्येतस्यां प्रथितप्रतियोगितायां पदकद्वयं प्राप्तवती लक्ष्यवेधक्रीडिका मनु भाकरः ह्यः स्वदेशं प्रत्यागता। भारतं प्रत्यागत्य नवदिल्ल्याः अन्ताराष्ट्रियविमानस्थानके तस्याः भव्यं स्वागतं जातम्। भारत श्रीलंका क्रिकेट दलयोः मध्ये एकदिवसीय क्रिकेट क्रीडा प्रारूपस्य स्पर्धात्रय समन्वितायाः श्रृङ्खलायाः तृतीया निर्णायिका च स्पर्धा ह्यः कोलम्बो नगरे क्रीडिता जाता, यत्र प्रथमं क्रीडिता श्रीलंका दलेन 7 क्रीडकहानिपुरस्सरम् 48-200 धावनाङ्कः अर्जिताः। श्रीलंकादलाय अविष्का फर्नाण्डो इत्यसौ सर्वाधिकान् 96 धावनाङ्कान् अर्जितवान्। तावत् लक्ष्यानुसरणक्रमे भारतीयप्रक्रमः यद्यपि रोहितशर्मणः कारणात् आदौ समीचीनः जातः, परं क्रीडातः तस्य बहिर्गते सति सम्पूर्णमपि दलम् 38-100 धावनाङ्कान् एव समर्जितुं समर्थम् अभवत्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।